श्रीनारदः पद्मजमेकधाः पितस्त्वया सृष्टमिदं जगत् किं विष्णुना वा गिरिशेन वा किम् अकर्तृकं वा सकलेश्वरः कः इति ऋतो जहासुतमाह साधु पृष्टं त्वया नारद मां शृणु त्वं विभाति देवी खलु सर्वशक्ति स्वरूपिणी सा भुवनस्य हेतुः एकं परं ब्रह्म सदद्वितीय मात्मेति वेदान्त वचोभिरुक्ता न सा पुमान् स्त्री च न निर्गुणा सा स्त्रीत्वं च पुंस्त्वं च गुणैर्दधाति सर्वं तदा वास्यमिथं जगत् सा जाता न सर्वं तत एव जातं तत्रैव सर्वं च भवेत् प्रलीनं सैवाखिलं नास्ति च किञ्चनान्यत् गौणानि चान्तः करणेन्द्रियाणि सा निर्गुणा वाङ्मतिगोचरा च सा स्तोत्रमन्त्रैः सगुणा महद्भिः संस्तूयते भक्तविपन्निहन्त्री सुधासमुद्रे वसतीयमार्या द्वीपे विचित्राद्भुतशक्तियुक्ता सर्वं जगत् यत् वशगं वयं च त्रिमूर्तयो नाम यदाश्रिता स्मः तत्तत्तशक्तित्रयमात्रभाज स्त्रीमूर्तयः पुत्रवयं विनीताः तदाज्ञया साधु सदापि कुर्मो ब्रह्माण्डसर्गस्थितिसंहृतिश्च दैवेन मूढं कविमातनोति सा दुर्बलं तु प्रबलं करोति पङ्गुं गिरिं लङ्घयते च मूकं कृपावती चातनुते सुवाचम् यत्किञ्चिदज्ञायि मया महत्त्वं देव्यास्तदुक्तं तव सङ्ग्रहेण सर्वत्र तद्वर्णय विस्तरेण विदत्स्व भक्तिं हृदये जनानाम् इति ऋतो जेन मुनिप्रसन्न स्तव प्रभावं करुणार्द्रचित्ते व्यासं तथान्यांश्च यथोचितं स प्रबोधयामास पवित्रवाग्भिः न मे गुरुस्त्वच्चरितस्य वक्ता न मे मतिस्त्वत्स्मरणैकसक्ता अवाच्यवक्ताहमकार्यकर्ता नमामि मातश्चरणाम्बुजं ते।